मित्राणि, नमस्कारः। षोडशस्य अभ्यासस्य अन्तिमे भागे भवतां स्वागतम्। अधुना वयम् एकादशात् अभ्यासात् आरभ्य यत् यत् एतावत्पर्यन्तं पठितवन्तः तस्य पुनस्मरणं कुर्मः। अत्र एकस्मिन् गद्यभागे काचित् कथा लिखिता अस्ति। प्रतिवाक्यम् एकं रिक्तस्थानम् अस्ति। रिक्तस्थाने यत् पदं पूरणीयं तस्य मूलशब्दः कोष्ठके लिखितः अस्ति। कथायाः प्रथमं वाक्यम् अस्ति, पुरा कस्मिंश्चित् मायादासः नाम नृपः आसीत्। अत्र कोष्ठके नगरा इति शब्दः अस्ति। तर्हि नगरा इति शब्दस्य कस्याः विभक्तेः पदं रिक्तस्थाने पूरणीयम्? नगरे इति सप्तमी विभक्तेः एकवचनस्य पदं रिक्तस्थाने पूरयामः। किमर्थम् अत्र सप्तमी विभक्तेः पदं रिक्तस्थाने पूरणीयम्? यतः मायादासः यस्य नगरस्य नृपः आसीत् तत् नगरं तस्य आधारः आसीत्। आधारे सप्तमी विभक्तिः भवति। अतः एव नगरे इति सप्तमी विभक्तेः पदं रिक्तस्थाने पूरयामः। पुरा कस्मिंश्चित् नगरे मायादासः नाम नृपः आसीत् इति वाक्यं भवति। कथायाः द्वितीयं वाक्यं पश्यामः। सः प्रभूतं वाञ्छति स्म। वाञ्छति स्म अर्थात् इच्छति स्म। यत् वस्तु प्राप्तुम् इच्छा भवति तत् वस्तु कर्म भवति इति वयम् एकादशे अभ्यासे पठितवन्तः। कर्मणि द्वितीया विभक्तिः भवति इति वयं जानीमः। अत्र मायादासः यत् वस्तु प्राप्तुम् इच्छति तस्य वस्तुनः मूलशब्दः सुवर्ण इति कोष्ठके अस्ति। तस्य द्वितीया विभक्तौ एकवचने सुवर्णम् इति पदं भवति। अतः सुवर्णम् इति पदं रिक्तस्थाने पूरयामः। सः प्रभूतं सुवर्णं वाञ्छति स्म इति वाक्यं भवति। कथायाः अग्रिमं वाक्यम् अस्ति, एकदा कश्चन मुनिः प्रासादम् आगतः। प्रासादम् आगतः अर्थात् राजभवनं प्रति आगतः। कोष्ठके नृप इति शब्दः अस्ति। वयं नृप इति शब्दस्य षष्ठीविभक्तेः एकवचनस्य रूपं रिक्तस्थाने पूरयामः। एकदा कश्चन मुनिः नृपस्य प्रासादम् आगतः इति वाक्यं भवति। किमर्थम् अत्र नृपस्य इति षष्ठीविभक्तेः प्रयोगः कृतः? यतः नृपः यः अस्ति तस्य प्रासादेन सह कश्चन सम्बन्धः अस्ति। सम्बन्धे षष्ठीविभक्तिः भवति इति वयं पञ्चदशे अभ्यासे पठितवन्तः। अतः एव नृपस्य इति षष्ठीविभक्तेः प्रयोगः क्रियते। कथायाम् अग्रिमं वाक्यम् अस्ति, राजा अवदत्, नमः, मम आतिथ्यं स्वीकरोतु। कोष्ठके मुनि इति शब्दः अस्ति। अतः रिक्तस्थाने मुनये इति चतुर्थ्यन्तं पदं पूरयामः। नमः मुनये, मम आतिथ्यं स्वीकरोतु इति वाक्यं भवति। अत्र किमर्थं चतुर्थी विभक्तेः प्रयोगं कुर्मः? यतः वाक्ये नमः इति पदम् अस्ति। नमः इति शब्दस्य योगे चतुर्थी विभक्तिः भवति इति वयं त्रयोदशे अभ्यासे पठितवन्तः। अतः एव मुनये इति चतुर्थी विभक्तेः प्रयोगं
कुर्मः। अग्रे वाक्यम् अस्ति राज्ञः सन्तुष्टः मुनिः एकं वरम् अयच्छत्। एतस्य वाक्यस्य भागद्वयं कुर्मः। प्रथमः भागः भवति राज्ञः मुनिः सन्तुष्टः जातः। अत्र सत्कारेण इति तृतीयायाः विभक्तेः पदं रिक्तस्थाने पूरयामः। राज्ञः सत्कारेण मुनिः सन्तुष्टः जातः इति वाक्यं भवति। किमर्थम् अत्र तृतीया विभक्तिः अस्ति? यतः अत्र सत्कारः करणम् अस्ति। सत्कारः कथं करणं भवति? तत्र 12 अभ्यासे वयं पठितवन्तः। यत् क्रियां कर्तुं यत् अत्यन्तं सहायकं भवति तत् करणं भवति। अस्मिन् वाक्ये अपि मुनिः सन्तुष्टः भवेत् इति एतदर्थं सत्कारः सहायकः भवति। अर्थात् सत्कारः करणम् अस्ति। करणे तृतीया विभक्तिः भवति इत्यपि वयं 12 अभ्यासे ज्ञातवन्तः। अत एव सत्कारेण इति तृतीया विभक्तेः पदं रिक्तस्थाने पूरितम्। अधुना वाक्यस्य अग्रिमं भागं पश्यामः। मुनिः एकं वरम् अयच्छत्। अत्र कोष्ठके नृपा इति शब्दः अस्ति। अतः रिक्तस्थाने नृपाय इति पदं पूरयामः। मुनिः नृपाय एकं वरम् अयच्छत् इति वाक्यं भवति। अत्र नृपाय इति चतुर्थी विभक्तेः प्रयोगः किमर्थं कृतः? यतः वाक्ये दा इति धातोः क्रियापदम् अस्ति। दा धातोः योगे चतुर्थी विभक्तिः भवति इति वयं 13 अभ्यासे पठितवन्तः। परन्तु दा इति धातोः क्रियापदं तु वाक्ये न दृश्यते खलु? अस्ति खलु अयच्छत् इति। सत्यं सत्यम्, अधुना स्मृतम्। दा इति धातोः स्थाने यच्छ इति आदेशः भवति। अतः अयच्छत् इति क्रियापदम् अपि दानार्थे एव भवति। दानार्थे चतुर्थी विभक्तिः भवति। अतः एव नृपाय इति चतुर्थ्यन्तं पदं रिक्तस्थाने पूरयामः। कथायाः अग्रिमं वाक्यम् अस्ति मुनिः अवदत्, हे राजन्, यत् रोचते तत् वद। कोष्ठके युष्मद् इति शब्दः अस्ति खलु? अतः वाक्ये युष्मद् शब्दस्य चतुर्थ्यन्तं पदं रिक्तस्थाने पूरयामः। युष्मद् इति शब्दस्य चतुर्थी एकवचने किं पदं भवति? आम्, समीचीनं, तुभ्यम् इति पदं भवति। वाक्ये ऋच् धातोः रोचते इति क्रियापदम् अस्ति। ऋच् धातोः योगे चतुर्थी विभक्तिः भवति इति वयं 13 अभ्यासे पठितवन्तः। अतः एव तुभ्यम् इति पदं रिक्तस्थाने पूरयामः। अग्रिमं वाक्यम् अस्ति मायादासः प्रार्थितवान्, हे, अहं वस्तु स्पृशामि, तत् वस्तु सुवर्णं भवतु। प्रथमे कोष्ठके मुनि इति शब्दः अस्ति। तस्मात् अग्रे सम्बोधनवाची चिह्नम् अपि अस्ति। अतः अवश्यमेव मुनिशब्दस्य सम्बोधनप्रथमायाः पदं प्रथमे रिक्तस्थाने पूरणीयम्। मुनिशब्दस्य सम्बोधनप्रथमा एकवचने किं रूपं भवति? एवं मुने इति रूपं भवति। अस्तु, अधुना द्वितीये रिक्तस्थाने किं पदं पूरणीयम् इति विचारयामः। द्वितीये कोष्ठके यद् इति सर्वनामशब्दः अस्ति।
ततः अग्रे वस्तु इति पदम् अस्ति। अत्र यद् इति शब्दः वस्तु इति पदस्य सर्वनामविशेषणम् अस्ति। अतः यद् इति शब्दस्य प्रथमाविभक्तेः एकवचनस्य रूपं रिक्तस्थाने पूरयामः। यद् शब्दस्य यत्, यः, या इत्यादीनि रूपाणि भवन्ति। अस्मिन् रिक्तस्थाने एतेषु किं पदं रिक्तस्थाने पूरयामः? अत्र यत् इति नपुंसकलिङ्गरूपं रिक्तस्थाने पूरयामः। कुतः यत् इति नपुंसकलिङ्गस्य पदं रिक्तस्थाने पूरणीयम्? यतः अस्मिन्नेव अभ्यासे वयं ज्ञातवन्तः यत् यस्मिन् लिङ्गे विशेष्यं भवति तस्मिन्नेव लिङ्गे सर्वनामविशेषणम् अपि भवति। वाक्ये वस्तु इति विशेष्यपदं नपुंसकलिङ्गे अस्ति। अतः एव तस्य सर्वनामविशेषणम् अपि नपुंसकलिङ्गे एव भवति। अतः एव यत् इति नपुंसकलिङ्गशब्दं रिक्तस्थाने पूरयामः। हे मुने, अहं यत् वस्तु स्पृशामि तत् वस्तु सुवर्णं भवतु इति वाक्यं भवति। अग्रिमं वाक्यं पश्यामः। मुनिः तथास्तु इति उक्त्वा बहिः निर्गतः। अत्र कोष्टके प्रासाद इति शब्दः अस्ति। रिक्तस्थाने प्रासादात् इति पञ्चमी विभक्तेः पदं पूरयामः। कुतः अत्र पञ्चमी विभक्तिः? यतः वाक्ये बहिः इति शब्दः अस्ति। बहिः इति शब्दस्य योगे पञ्चमी विभक्तिः भवति इति वयं चतुर्दशे अभ्यासे पठितवन्तः। मुनिः तथास्तु इति उक्त्वा प्रासादात् बहिः निर्गतः इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति अनुरक्तः नृपः यत् वस्तु स्पृष्टवान् तत् वस्तु सुवर्णमयं जातम्। कोष्टके सुवर्ण इति शब्दः अस्ति। सुवर्णे इति सप्तम्यन्तं पदं रिक्तस्थाने पूरयामः। किमर्थं सप्तम्यन्तं पदं रिक्तस्थाने पूरणीयम्? यतः वाक्ये आसक्तेः विषये उक्तम् अस्ति। अनुरक्तः अर्थात् आसक्तः। यस्मिन् आसक्तिः भवति तत्र सप्तमी विभक्तिः भवति इति वयम् अस्मिन्नेव अभ्यासे पठितवन्तः। मायादासस्य सुवर्णे आसक्तिः अस्ति खलु? अतः एव सुवर्णे इति सप्तम्यन्तं पदं रिक्तस्थाने पूरयामः। सुवर्णे अनुरक्तः नृपः यत् वस्तु स्पृष्टवान् तत् वस्तु सुवर्णमयं जातम् इति वाक्यं भवति। मायादासः अग्रे किं कृतवान् इति पश्यामः। परितः भ्रान्त्वा सः सर्वान् अस्पृशत्। प्रथमे कोष्टके उद्यान इति शब्दः अस्ति। वाक्ये परितः इति शब्दस्य योगः अपि अस्ति। अतः रिक्तस्थाने उद्यानम् इति द्वितीया विभक्तेः एकवचनं पूरयामः। अत्र द्वितीया विभक्तेः पदं किमर्थं पूर्यते? यतः एकादशे अभ्यासे वयं पठितवन्तः यत् परितः इति शब्दस्य योगे द्वितीया विभक्तिः भवति। द्वितीये कोष्टके तु वृक्ष इति शब्दः अस्ति। वाक्ये अस्पृशत् इति क्रियापदम् अस्ति। अत्र मायादासः इति कर्ता स्पर्शक्रियां कृत्वा वृक्षाः सुवर्णमयाः भवन्तु इति इच्छति। अर्थात् वृक्षाः अत्र कर्मभूताः सन्ति। कर्मणि द्वितीया विभक्तिः भवति इति वयम् एकादशे अभ्यासे ज्ञातवन्तः। अतः वृक्षान् इति
द्वितीया बहुवचनस्य पदं रिक्तस्थाने पूरयामः। द्वितीया विभक्तेः बहुवचनस्य एव रूपम् अत्र पूरणीयम् इति कथं ज्ञातम्? यतः वाक्ये सर्वान् इति विशेषणपदं बहुवचने अस्ति खलु, अतः तस्य विशेष्यम् अपि बहुवचने एव भवेत् इति अस्माभिः अनुमानं कृतम्। उत्तमम्। उद्यानं परितः भ्रान्त्वा सः सर्वान् वृक्षान् अस्पृशत् इति वाक्यं भवति। अग्रे किं जातम् इति पश्यामः। ते सर्वे वृक्षाः जाताः। अत्र कोष्ठके सुवर्णमया इति शब्दः अस्ति। रिक्तस्थाने सुवर्णमयाः इति शब्दं पूरयामः। किमर्थं सुवर्णमयाः इति प्रथमान्तं पदं पूरणीयम्? यतः सुवर्णमयाः इति पदं वृक्षाः इति पदस्य विशेषणं भवति। वृक्षाः इति विशेष्यपदं प्रथमाविभक्तौ अस्ति, अतः सुवर्णमयाः इति विशेषणपदम् अपि प्रथमायां विभक्तौ एव भवति। ते सर्वे वृक्षाः सुवर्णमयाः जाताः इति वाक्यं भवति। अग्रे किं जातम् इति पश्यामः। तृषा पीडितः सः पातुम् इष्टवान्। तृषा पीडितः अर्थात् पिपासया व्याकुलः। कोष्ठके विद्यमानस्य जल इति शब्दस्य द्वितीया विभक्तेः जलम् इति पदं रिक्तस्थाने पूरयामः। स्मरन्ति वा अत्र किमर्थं द्वितीया विभक्तिः भवति? आम्, उत्तमम्। तत्र एकादशे अभ्यासे वयं पठितवन्तः यत् तुमुन् प्रत्ययस्य योगे अपि द्वितीया विभक्तिः भवति। वाक्ये पातुम् इति पदे तुमुन् प्रत्ययः अस्ति, अतः एव तस्य योगे जलम् इति द्वितीया विभक्तेः प्रयोगं कुर्मः। तृषा पीडितः सः जलं पातुम् इष्टवान् इति वाक्यं भवति। अग्रे किं जातम् इति पश्यामः। तत् जलम् अपि जातम्। अत्र कोष्ठके सुवर्णमया इति शब्दः अस्ति, अतः रिक्तस्थाने सुवर्णमयम् इति प्रथमान्तं पदं पूरयामः। सुवर्णमयम् इति पदं जलम् इति पदस्य विशेषणं भवति। जलम् इति विशेष्यं प्रथमाविभक्तौ अस्ति खलु, अतः एव सुवर्णमयम् इति विशेषणम् अपि प्रथमायां विभक्तौ एव भवति। तत् जलम् अपि सुवर्णमयं जातम् इति वाक्यं भवति। अग्रे अस्ति एवमेव भोजनम् अपि। अत्र कोष्ठके किमपि पदं नास्ति, अतः रिक्तस्थाने किं पूरणीयम्? अत्र सुवर्णमयं जातम् इति पूरयामः। सुवर्णमयं जातम् इति पदद्वयमेव अत्र किमर्थं पूरितम्? प्रसङ्गानुसारं पूरितम्, अर्थात् मायादासः यस्य वस्तुनः स्पर्शं करोति तत् वस्तु सुवर्णमयं जायते इति कथायाः प्रसङ्गः अस्ति। अतः अत्रापि भोजनस्य स्पर्शं सः यदा कृतवान् तदा भोजनम् अपि सुवर्णमयं जातम्। अतः एव सुवर्णमयं जातम् इति पदद्वयं रिक्तस्थाने पूरितम्। एवमेव भोजनम् अपि सुवर्णमयं जातम् इति वाक्यं भवति। अधुना मायादासः कथम् अनुभवति इति पश्यामः। तस्य अश्रूणि अपतन्। अत्र कोष्ठके नेत्रा इति शब्दः अस्ति। रिक्तस्थाने नेत्राभ्याम् इति पञ्चमी विभक्तेः पदं स्थापयामः। अत्र किमर्थं पञ्चमी विभक्तिः?
तत्र चतुर्दशे अभ्यासे वयं पठितवन्तः यत् यस्मात् स्थानात् कस्यचित् वस्तुनः पृथक्करणं भवति तत् स्थानम् अपादानं भवति। अपादाने पञ्चमी विभक्तिः भवति। अत्रापि अश्रूणि यस्मात् पृथक् भवन्ति तत् नेत्रम् अस्ति, अर्थात् नेत्रम् अपादानम् अस्ति। अपादाने पञ्चमी विभक्तिः भवति। अतः एव नेत्राभ्याम् इति पञ्चमी विभक्तेः पदं रिक्तस्थाने पूरयामः। तस्य नेत्राभ्याम् अश्रूणि अपतन् इति वाक्यं भवति। मायादासः अतिदुःखी अस्ति। अनन्तरं तस्य पुत्री समीपे आगता। नृप इति शब्दः कोष्ठके अस्ति। नृपस्य इति षष्ठीविभक्त्यन्तं पदं रिक्तस्थाने पूरयामः। अत्र किमर्थं षष्ठीविभक्त्यन्तं पदं रिक्तस्थाने पूरणीयम्? यतः पञ्चदशे अभ्यासे वयं पठितवन्तः यत् समीपे इति शब्दस्य योगे षष्ठीविभक्तिः भवति। अतः एव नृपस्य इति पदं रिक्तस्थाने पूरयामः। तस्य पुत्री नृपस्य समीपे आगता इति वाक्यं भवति। अत्र नृपः कः अस्ति? अत्र नृपः मायादासः अस्ति। अग्रे नृपः किं कृतवान् इति पश्यामः। नृपः अपि स्पृष्टवान्। सापि जाता। प्रथमे कोष्ठके तद् इति सर्वनामशब्दः अस्ति। अत्र नृपः स्पर्शक्रियाद्वारा याम् इच्छति सा पुत्री अस्ति, अर्थात् पुत्री कर्म अस्ति। वाक्ये पुत्री इति शब्दस्य स्थाने तद् इति सर्वनामविशेषणस्य एव प्रयोगः कृतः अस्ति। अतः स्पष्टम् अस्ति यत् तद् इति शब्दस्य स्त्रीलिङ्गस्य एव पदं रिक्तस्थाने आगमिष्यति। तर्हि प्रथमे रिक्तस्थाने ताम् इति पदं पूरयामः। द्वितीये कोष्ठके सुवर्णमया इति शब्दः अस्ति। अस्मिन् सुवर्णमया इति विशेषणपदं पूरयामः। एषः शब्दः पुत्र्याः विशेषणशब्दः अस्ति। पुत्री इति विशेष्यपदं स्त्रीलिङ्गे खलु? अतः सुवर्णमया इति विशेषणपदम् अपि स्त्रीलिङ्गे एव भवति। परन्तु वाक्ये तु पुत्री इति विशेष्यपदं नास्ति खलु? सत्यं, यद्यपि वाक्ये पुत्री इति पदं नास्ति, तथापि कथायाः प्रसङ्गकारणात् पुत्रीशब्दस्य अत्र वाक्ये अपि उपस्थितिः भवति। नृपः तामपि स्पृष्टवान्। सापि सुवर्णमया जाता इति वाक्यं भवति। अधुना तु मायादासस्य दुःखं बहु वर्धितं। सः अग्रे किं करोति इति पश्यामः। अत्यन्तदुःखितः नृपः पुनः समीपं गतः। कोष्ठके मुनि इति शब्दः अस्ति। मुनेः इति षष्ट्यन्तं पदं रिक्तस्थाने पूरयामः। वाक्ये समीपम् इति शब्दः अस्ति। वयं पूर्वं पठितवन्तः यत् समीपम् इति शब्दस्य योगे षष्ठीविभक्तिः भवति। अतः एव मुनेः इति पदं रिक्तस्थाने पूरयामः। अत्यन्तदुःखितः नृपः पुनः मुनेः समीपं गतः इति वाक्यं भवति। नृपः अग्रे किं करोति इति चेत् नृपः पादयोः पतित्वा क्षमाम् अयाचत। अत्रापि मुनि इति शब्दः कोष्ठके अस्ति।
अस्मिन् रिक्तस्थाने अपि मुनेः इति षष्ठीविभक्तेः पदं पूरणीयं भवति। अत्र किमर्थं षष्ठीविभक्तिः भवेत्? यतः मुनेः पादाभ्यां सह सम्बन्धः अस्ति। यत्र सम्बन्धः भवति तत्र षष्ठीविभक्तिः भवति इति वयं 15 अभ्यासे पठितवन्तः। अतः एव मुनेः इति पदं रिक्तस्थाने पूरयामः। नृपः मुनेः पादयोः पतित्वा क्षमाम् अयाचत इति वाक्यं भवति। मायादासः मुनिं प्रति करुणस्वरेण वदति, मम न अभिलाषः। अत्र कोष्टके कनक इति शब्दः अस्ति। रिक्तस्थाने कनके इति सप्तमी विभक्तेः पदं पूरयामः। अस्मिन्नेव अभ्यासे पूर्वं वयं पठितवन्तः यत् यस्मिन् अभिलाषः भवति अथवा न भवति तत्र सप्तमी विभक्तिः भवति इति। अत्र कनके अभिलाषः नास्ति, अतः एव कनके इति सप्तमी विभक्तेः प्रयोगं कुर्मः। मम कनके न अभिलाषः इति वाक्यं भवति। मायादासः याचनां करोति यत् मम पुत्री मम वाटिका च यथावत् भवतु। किं मे प्रयोजनं? कोष्टके कनक इति शब्दः अस्ति। रिक्तस्थाने कनकेन इति तृतीया विभक्तेः पदं पूरयामः। अत्र तृतीया विभक्तिः किमर्थं प्रयुज्यते? यतः 12 अभ्यासे वयं पठितवन्तः यत् येन प्रयोजनं भवति अथवा न भवति तत्र तृतीया विभक्तिः भवति। अस्मिन् वाक्ये येन प्रयोजनं नास्ति तत् कनकम् अस्ति, अतः एव कनकेन इति तृतीया विभक्तेः पदं रिक्तस्थाने पूरयामः। मम पुत्री मम वाटिका च यथावत् भवतु। किं मे कनकेन प्रयोजनम् इति वाक्यं भवति। नृपः मायादासः मुनेः सविधे प्रार्थनां करोति, वदति च, अहं बुभुक्षितः पिपासितः मरिष्यामि, मम पुत्री अपि मम कृते न लभ्यते इत्यादि। तदा मुनिः किं कृतवान् इति पश्यामः। मुनिः जलम् आदाय अयच्छत् अकथयत् च। अत्र प्रथमे कोष्टके जलपात्र इति शब्दः अस्ति। रिक्तस्थाने जलपात्रात् इति पदं पूरयामः। वयम् अत्र पश्यामः यत् जलस्य यस्मात् पृथक्करणं भवति तत् जलपात्रम् अस्ति। अर्थात् जलपात्रम् अपादानम् अस्ति। अपादाने पञ्चमी विभक्तिः भवति इति वयं पूर्वं पठितवन्तः। अतः एव जलपात्रात् इति पञ्चमी विभक्तेः पदं रिक्तस्थाने पूरयामः। द्वितीये कोष्टके भूपति इति शब्दः अस्ति। रिक्तस्थाने भूपतये इति चतुर्थी विभक्तेः पदं स्थापयामः। वाक्ये अयच्छत् इति क्रियापदम् अस्ति, यस्य अर्थः भवति दत्तवान् इति। दत्तवान् इति पदं दा धातोः अस्ति। अभ्यासे वयं पठितवन्तः यत् दा धातोः योगे चतुर्थी विभक्तिः भवति। अयच्छत् इत्यत्रापि दा इति धातुः भवति। अतः एव एतस्य योगे भूपतये इति चतुर्थी विभक्तेः प्रयोगं कुर्मः। मुनिः जलपात्रात् जलम् आदाय भूपतये अयच्छत् अकथयत् च इति वाक्यं भवति। मुनिः किम् अकथयत् इति पश्यामः। एतत् जलम्
उपरि यदा पात्यते तदा सर्वाणि वस्तूनि प्राकृतरूपे परिवर्तितानि भविष्यन्ति। तव वरशक्तिः अपि लुप्ता भविष्यति। कोष्टके वस्तु इति शब्दः दृश्यते। वयं वस्तूनाम् इति षष्ट्यन्तं पदं रिक्तस्थाने पूरयामः। स्मरन्ति वा अत्र किमर्थं षष्ठीविभक्तिः भवति? आम्, उत्तमम्। 15 अभ्यासे उक्तम् अस्ति यत् उपरि इति शब्दस्य योगे षष्ठीविभक्तिः भवति। वाक्ये उपरि इति शब्दः आगतः अस्ति, अतः एव तस्य योगे वस्तूनाम् इति षष्ठीविभक्तेः प्रयोगं कुर्मः। एतत् जलं वस्तूनाम् उपरि यदा पात्यते तदा सर्वाणि वस्तूनि प्राकृतरूपे परिवर्तितानि भविष्यन्ति। तव वरशक्तिः अपि लुप्ता भविष्यति इति वाक्यं भवति। सर्वान्ते किं जातम् इति पश्यामः। मायादासः जलम् आदाय उपरि अपातयत्। सर्वम् उद्यानम् अपि तत्क्षणमेव यथावत् सञ्जातम्। अतः एव उच्यते लोभः व्याधिरनन्तकः। कोष्ठके पुत्री इति शब्दः अस्ति। अस्मिन् वाक्ये अपि उपरि इति शब्दस्य योगः अस्ति, अतः रिक्तस्थाने पुत्र्याः इति षष्ठीविभक्तेः पदं स्थापयामः। मायादासः जलम् आदाय पुत्र्याः उपरि अपातयत् इति वाक्यं भवति। मित्राणि, अस्मिन् 16 अभ्यासे वयं किं किं पठितवन्तः इति किञ्चित् स्मरामः। सर्वादौ वयं पठितवन्तः यत् आधारे सप्तमी विभक्तिः भवति। यथा आसन्दे उपविशति। अत्र उपवेशनक्रियायाः आधारः आसन्दः अस्ति, अतः एव आसन्दे इति सप्तमी विभक्तेः प्रयोगः भवति। तदनन्तरं पठितं यत् स्निह् विश्वस् धात्वादीनां योगे अपि सप्तमी विभक्तिः भवति। यथा माता पुत्रे स्निह्यति। अत्र वाक्ये वयं पश्यामः यत् स्निह् धातोः योगः अस्ति, अतः एव पुत्रे इति सप्तमी विभक्तेः प्रयोगः भवति। अग्रे पठितं यत् यत्र प्रहारः अथवा ग्रहणं भवति तत्रापि सप्तमी विभक्तिः भवति। यथा भीमः कण्ठे प्राहरत्। अत्र भीमः यत्र प्रहारं कृतवान् सः कण्ठः अस्ति, अतः एव कण्ठे इति सप्तमी विभक्तेः प्रयोगं कुर्मः। ततः परं पठितं यत् समयबोधकेषु पदेषु अपि सप्तमी विभक्तिः भवति। यथा पञ्चवादने पाठः अस्ति। अत्र समयबोधकं पदं भवति पञ्चवादनम् इति, अतः एव तत्र पञ्चवादने इति सप्तमी विभक्तेः प्रयोगं कुर्मः। अनन्तरम् अस्माभिः ज्ञातं यत् यस्मिन् कुशलः, निपुणः, प्रवीणः अथवा पण्डितः भवति तत्रापि सप्तमी विभक्तिः भवति। यथा कल्पना चावला विज्ञाने निपुणा अस्ति। अत्र कल्पना चावला यस्मिन् निपुणा अस्ति तत् विज्ञानम् अस्ति, अतः एव विज्ञाने इति सप्तमी विभक्तेः प्रयोगं कुर्मः। ततः अग्रे अस्माभिः पठितं यत् यस्मिन् अभिलाषः, अनुरागः, आसक्तिः अथवा स्नेहः भवति तत्रापि सप्तमी विभक्तिः भवति। यथा मायादासस्य सुवर्णे आसक्तिः अस्ति। अत्र मायादासस्य यस्मिन् आसक्तिः अस्ति तत् सुवर्णम् अस्ति, अतः एव सुवर्णे इति
सप्तमीविभक्तेः प्रयोगः भवति। तदनन्तरं पठितं यत् निर्धारणे षष्ठी अथवा सप्तमी विभक्तिः भवति। यथा बालकानाम् अथवा बालकेषु रामः श्रेष्ठः अस्ति। अत्र ये बालकाः सन्ति तेषु निर्धारणं कुर्मः। अतः एव बालकानाम् इति षष्ठी अथवा बालकेषु इति सप्तमी विभक्तिः भवति। ततः पठितं यत् एकस्याः क्रियायाः समाप्तौ यदा अन्या क्रिया आरब्धा भवति तदा समाप्ते कार्ये कर्तरि च सप्तमी विभक्तिः भवति। यथा कक्ष्यातः अध्यापके बहिः गते छात्राः कोलाहलम् आरब्धवन्तः। अत्र प्रथमा क्रिया अस्ति अध्यापकस्य कक्ष्यातः बहिर्गमनम्। एतस्याः प्रथमायाः क्रियायाः समाप्तेः अनन्तरं कोलाहलः इति द्वितीया क्रिया आरभ्यते। अतः एव प्रथमायाः क्रियायाः कर्ता यः अस्ति अध्यापकः तत्र प्रथमा च या क्रिया अस्ति तत्र सप्तमी विभक्तेः प्रयोगः भवति। अतः एव वाक्ये वयं पश्यामः यत् अध्यापके इत्यत्र गते इत्यत्र च सप्तमी विभक्तिः भवति। सर्वान्ते वयं ज्ञातवन्तः यत् सप्तम्यन्तपदानां विशेषणेषु अपि सप्तमी विभक्तिः भवति। यथा एतस्मिन् भवने 50 प्रकोष्ठाः सन्ति। अत्र भवने इति विशेष्यपदे सप्तमी विभक्तिः अस्ति। अतः एव एतस्मिन् इति विशेषणपदम् अपि सप्तम्यां विभक्तौ एव भवति। एवं प्रकारेण अस्मिन् अभ्यासे वयं सप्तमी विभक्तेः विषये पठितवन्तः। मित्राणि, वयं सप्तमी विभक्तेः विषये पठितानाम् अंशानां सम्यक्तया अभ्यासं कृत्वा स्वभाषायाः सौष्ठवं वर्धितुं शक्नुमः। मित्राणि, एवं प्रकारेण षोडशस्य अभ्यासस्य अन्तिमः भागः अत्र समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।